ఇదే సినిమా ఒక్కసారి ఇక్కడ తర్వాత సార్ ఇక్కడ లుక్ సార్ అమ్మర్ సార్ ఓకే సైలెన్స్ రెడీ సార్ ఆర్డర్ రోల్ కెమెరా దేవాస్ మీడియా అండ్ ఎంటర్టైన్మెంట్స్ ప్రైవేట్ లిమిటెడ్ ప్రొడక్షన్ నంబర్ 4 చిత్రం ప్రారంభోత్సవం విజయోస్తు దిగ్విజయోస్తు ఓం అరుణాచల శివాయ నమః యాక్షన్ लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः एष मिन्धे मरिष्यामि हृदयस्तो जनार्दनः ओम जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राजवेन अभिपालिताः दासोऽहं कोसलेन्द्रश्च रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः नरावन सहस्रमे युद्धे प्रतिबलं भवेद् शिलाभिस्तु प्रहरदाः पादाप इष्टि सहस्रतः अर्ध इत्वां पुरीं लंकां अभिवात्या च मैथिली समुद्रार्तो गमिष्यामि निषदां सर्वरक्षसाम् ओम अयम् मुहूर्त शुभमुहूर्त सुमुहूर्तोऽस्तु एतत् मुहूर्तकाले सूर्याधीनां नवानां ग्रहाणाम् अत्यन्ता आनुकूल्यता बल सिद्धिरस्तु ओम भद्रं कर्णे पूजितां भक्तानुकंपितं देवं जगत्कारणमच्युतं आविर्भूतं च सुष्टुधो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो घनपतये नमः प्रमदपतये नमस्ते अस्तु नमस्ते नमस्ते अस्तु लंबोदराय एकदंताय विघ्न विनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः तत्पुरुषाय तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो धन्ते प्रचोदयात् पशात सकल दोष निवृत्ति द्वार अखंड राज्यलक्ष्मी योग्यता सिद्ध्यर्थम मम चलनचित्र सकल कार्य निर्विघ्न परि समाप्ति द्वार मम सकल अनुष्ठान सिद्ध्यर्थम मम
दिग्विजय दिग्विजय परिपरी परिपरी समाप्ति समाप्ति द्वारा द्वारा मम इष्टदेवता इष्टदेवता अनुग्रह प्रसाद प्रसाद सिद्धि सिद्धि द्वारा द्वारा गणपति गणपति अनुग्रह कटाक्ष फल फल सिद्धि सिद्धि द्वारा नवग्रह नवग्रह दोष दोष निवृत्ति निवृत्ति द्वारा द्वारा सकल देवता सकल देवता पूज्यां पूज्यां करिष्ये करिष्ये मूड गणपति अम्मवारी దగ్గర వెంకటేశ్వర పూల్ పెట్టి ओम सुमुखैश्चकन्धश्च कपिलो गजकन्यकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षा बालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्भोस्कन्ध पूर्वजा षोडशैतानि नामान्यपटेञ्चन्युः विद्यारम्भेद प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्य न जायते ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यत्राः श्रीरङ्गैः सुष्टवागंसस्तनोभिः विषेम देवहितं युधायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेधाः स्वस्ति नस्तारिक्ष अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शांति शांति शांतिः मूड साल दिखते को पैसे आओ मूड साल दिखते डिस्ट्रिक्ट बोर्ड में दोस्त मूड साल क्लॉक ले मूड साल दोस्त इसके पर निहार भी ना क्लॉक ले एंड क्लॉक मूड साल पढ़ दे क्लिक पढ़ दे मूड साल ले दे या फल ये भूता प्रचलन्ति देवी भले मित्र दौर दस्य प्रेष्यान देव्यो भले पुष्टे कामो हरे मई पुष्टे मुष्टे पतिर तधातु कोटे से नियोजन में पढ़ या फल निर्यापना पुष्पायाश्च पुष्पिनी बृहस्पति प्रसोधा तानो मंजंतो गुम्हसः ओम जात वेद सेसुन वाम सुम्राति हेतो निदहति वेदः सनः परोषद दुर्गान विश्वानावेव सिंधुं धृता तज्ञः तामग्निवर्णां तपसा ज्वलन्ते वैरोचने कर्मफलाधिष्ठान दुर्गां देवेघुं शरणमहं प्रपद्येद सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति भिरति दुर्गान् विश्वा ओश्च पृथिवी बहुलान् उर्वीभव तोकादन्याशव्योः विश्वानि नो दुर्गः जातवेधा सिन्धुन्ना वादृता त्वरिषे अग्ने अत्रिवन्मनसा ग्राणो अस्माकं भोज्यवितान् తనూనా అమృత నాధితకం సహమాన ముగ్రం అగ్నిగం వేమ పరమాత్మస్తం కుసర కొట్టండి తన పరోషదతి దుర్గాని విశ్వాన్ నా వేమ సింధుం ద్రితాత్యగ్ని తామగ్నివర్ణాం తపసాధ్వరంతే వైరోచనే కర్మఫలే దృష్టాం దుర్గాం దేవేగం శరణమహం ప్రపద్యేద సుతరసితరసే నమః अग्ने क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः नरावणसहस्रमे युद्धे प्रतिफलं भवेद् शिलाभिस्तु प्रहरताः बाधाप इष्टिसहस्रर्चः अर्ध इत्वान् पुरीं लङ्कां अभिवाध्या च मैथिलीं समुद्रार्तो गमिष्यामि निषदां सर्वरक्षसाम् ओम भद्रं कर्णेभिः श्रुणुयाम देवाः भद्रं पश्येमाक्षभिर्यजित्राः श्रीरङ्गैः सुष्टवागंसस्तनोभिः विषेम देवहितं युधायुः स्वस्ति न इन्द्रो वृद्धश्रवाः
स्वस्तिन पूषा विश्ववेदाः स्वस्तिनस्तारिक्षो अरिष्टनेमिः स्वस्तिनो बृहस्पतिर्दधातु ओम शांति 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 हरिः ओम नम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव सर्वं कल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं रथं वच्मे सत्यं वच्मे अवत्वमाम् अववक्तारम् अवश्रोतारम् अवधातारम् अवानूचारमवशिष्यम् अवपश्चात्ताद् अवप्रस्ताद् अवोत्तरत्तादुः अवदक्षिणात्ताद् अवचोर्ध्वात्ताद् अभादरत्तताद् सर्वतो मां पाहि पाहि समन्ताद् त्वं वाङ्मयस्त्वं चिन्मयः आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जागिते सर्वं जगदं तत्त्वो जागिते सर्वं जगदं परिश्रम परिश्रम अधिकारिक अधिकारी योग्यता योग्यता सिद्ध्यर्थम सिद्ध्यर्थम अखंड अखंड दिग्विजय दिग्विजय प्राप्त्यर्थम प्राप्त्यर्थम राजमुखे राजमुखे राजद्वारे राजद्वारे दिग्विजय दिग्विजय सकल सकल कार्य कार्य निर्विघ्न निर्विघ्न परि परि समाप्त्यर्थम समाप्त्यर्थम मम मम मनस्संकल्पिता मनस्संकल्पिता यावत् यावत् सकल सकल होश होश निवृत्ति निवृत्ति धारा धारा मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनाध्यायन्ति नित्यं ब्रह्मात्मं विष्णुत्वं रुद्रस्य इन्द्रस्य अग्निस्यं वायुस्वं सूर्यस्वं चन्द्रमामस्वं ब्रह्म भूर्भुवस्वरोम् गणाधीं पूर्वमुच्चार्य वर्णाधीं गधन्धरम् अनुस्वारः परतरः अर्धेऽञ्जुलसितम् तारेण रुद्धम् एतत्तमनुस्वररूपम् अगारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार्यश्च आन्ध्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धिः सैषा गणेश विद्यः गणक ऋषिः नृत्रद्गायत्री दिन्दः गणपतिर्देवता श्रीमहागणपतये नमः यजमानस्य नूतनजलनिधिकारिकयोग्यतासिद्ध्यर्थम् शुभमुहूर्तकाले सूर्याधीनां नवानां ग्रहाणामत्यन्त आनुकूल्यताफलसिद्धिरस्तु ओम अमोद्यमिता कृतनाधिकं सहमानमुग्रमग्निभेमरमाधिस्ताद सनः परोश्च धति दुर्गान् विश्वा क्षामद्देवो अधिहृताग्निः रत्नोऽसि कमेढ्यो अध्वरेशिनाच्च होता नभ्यच्च सच्चे स्वाञ्चा आग्नेदनभङ्गिप्रयस्वास्मभ्यञ्च सौभगमायुधस्व गोभिर्जुष्टमयुधोन्हितं दवेन्द्र विष्णोरनुसंसुदेवः नाकस्य पृष्ठमपि शम्भसा नो वैष्णवे लोक इहमाधयन्ताम् कात्यायनाय विद्महे कन्यकुमार धीमहि तन्नो दीर्घः प्रचोदयात् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहे तेजस्विनामधीतमस्तु मा विद्विषावहे शान्ति शान्ति शान्तिः ये भूतान् प्रतिरन्ते विफलिम् इत्युतो विदधस्य प्रेष्याः तेभ्यो फलिं पुष्टिगामो हरे मयि पुष्टिं पुष्टिपतिर्ददातुः Thank you.
पक्षम योरवृणीमहे घातम यज्ञाय घातम यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगात भेषजम् शुम्नो अस्तु द्विपदेशं चतुष्पदेन देवस्य धीमहि धियो यो न प्रचोदयात् चिन्तार देवरिषिञ्चामि अमृतमस्तु अमृतो वर्णवसे ओम प्राणाय स्वाहा अभानाय स्वाहा ज्ञानाय स्वाहा समानाय स्वाहा। भिकटोत्कट सुन्दर धन्ति मुखं भुजगेन्द्रसु सर्पगदाभरणम् खजनीलगजेन्द्रगणाधिपतिं प्रणतोऽस्मि विनायकहस्ति मुखं सुरसुरगणपति सुन्दरकेशं ऋषि ऋषि गणपति यज्ञसमानं भव भव गणपति पद्मशरीरम् जय जय गणपति दिव्य नमस्ते गजमुख वक्त्रं गिरिजापुत्रं घनगुणमित्रं गणपति मीशप्रियं करधृतपरशं कङ्कणपाणिं पफलितपद्मरुचिं तस्मादुकारुण्यभावेन रक्ष रक्ष जगदीश्वरे आत्मरक्षपूर्वमस्कारां समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपा यत्पूजितं मय देवा परिपूर्णं दधस्तु मे अनय ध्यान आवाहनादि षोडशोपचार भगवान् सर्वात्मिक सुप्रीता सुप्रसन्नावृता भवतु। एतत्फलं श्री परमेश्वरार्पणमस्तु परियानन्तरायाय सर्वस्तो मोतिरात्रमुत्तरमहर्भवते सर्वस्याप्ते सर्वसिद्धित्ये सर्वमेव तेनाप्नोति सर्वति शतमि शतमरुच एनावर्तयन्ते शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमि शतं दीर्घमायुः धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं सकल अनुग्रहदेवता कटाक्षफलसिद्धिद्वारा अखण्डराज्यलक्ष्मी योग्यतासिद्धिद्वारा शरणसित्रधिकारिक योग्यता सिद्धिरस्तु तथास्तु। सुमुखैश्च गन्धश्च कविलो गदरन्निकलं भो दृष्टविकटो विघ्नराजो घनाधिपा मनसुल भिन्नं पेट्टुकोंडि मनसि సార్ తన హ్యాండ్ జస్ట్ అలా పడుతుంది స్విచ్ ఆన్ చేసినట్టుగా కాదు కాదు కింద కింద సార్ హలో రైట్ అండి రైట్ అండి రైట్ అండి రైట్ అండి ఏ సార్ లుకే లుకే సార్ సార్ లుకే లుకే రెడీ రెడీ సార్ ఒకసారి ఇక్కడ ఇక్కడ సార్ నువ్వు ఇడిదిరు కమ్మా అన్నా నువ్వు ఇట్లా ఉంది సార్ దగ్గరకు ఉన్నాను అన్నా మీ ఇద్దరు కూడా కొద్ది దగ్గరకు ఉన్నాను రెడీ స్మైల్ సార్ లుక్ హియర్ సార్ కొద్ది చిన్న ఉంది సార్ రెడీ కొద్ది చిన్న ఉంది సార్ లుక్ హియర్ సార్
సార్ ఒకసారి చూస్తా సుహాస్ కృష్ణ ఓకే అయింది సార్ ఒకసారి గుడ్ తీసి పెట్టుకు సార్ ఇప్పుడు ఒకసారి ఇలా సార్ నేను బయలుదేరుతున్నాను చూసుకొని బయటకు వస్తాను ఒకసారి సేమ్ సార్ సార్ వెరీ డైరెక్ట్ సార్ సార్ ఇక్కడ వన్ మోర్ రెడీ ఓకే సరే సార్ ఇచ్చేసాను